पत्न्यै नमः ओम सर्वस्य देवस्य पत्न्यै नमः ओम ईशानस्य देवस्य पत्न्यै नमः ओम वसुदेवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम महतो देवस्य पत्न्यै नमः श्री भ्रमराम्बा समेत मल्लिकार्जुन महास्वामिने नमः नानाविध परिमल पत्र पुष्पाणि समर्पयामि धूपम् ओम वनस्पतिरसोपेतो गन्धाढ्यो धूपोत्तमः सर्वदेवानां धूपायं प्रजगच्छदा धूरसि धूर्वधूर्वन्तं धूर्वदं योऽस्मात् वयं धूर्वामः श्री भ्रमराम्बा समेत मल्लिकार्जुन स्वामिने नमः दिव्य परिमल धूपमाग्रापयामि साक्षात् प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम्